नमो नमः। केंद्रीय संस्कृत विश्वविद्यालयः शिक्षाशास्त्री प्रवेश परीक्षा उत्तरितं प्रश्नपत्रम् भवतां पुरस्तात् वर्तते। संस्कृत भाषा दक्षता। सुमंगली इत्यत्र स्त्री प्रत्ययः गीप गीश कीन ई गीप प्रत्ययः। सूत्रं वर्तते केवल मामक भागधेय पापापर समानार्यकृत सुमंगल भेषजाच्च इति। मूषिका इत्यत्र कः स्त्री प्रत्ययः? डाप गीष टाप चाप टाप प्रत्ययः। प्रतिदिनम् इत्यत्र कः समासः? अव्ययीभावः कर्मधारयः तत्पुरुषः प्रादिसमासः। दिनं दिनं प्रति इति प्रतिदिनम् अव्ययीभावसमासः। पञ्चपुत्रः इत्यत्र समासः। द्विगुः बहुव्रीहिः तत्पुरुषः कर्मधारयः। बहुव्रीहिः। पञ्चपुत्राः यस्य सः इति विग्रहः। अधनम् इत्यस्य विग्रहवाक्यमिदमस्ति। नास्ति धनं न हि धनम् अधनं न धनम्। न धनम् इति अधनम्। न तत्पुरुष समासः। काकोलूकम् इत्यत्र कः समासः? द्विगुः द्वन्द्वः बहुव्रीहिः अव्ययीभावः द्वन्द्व समासः। सूत्रं वर्तते येषाञ्च विरोधः शाश्वतिकः। तिसॄणां रात्रीणां समाहारः। त्रिरात्रिः त्रिरात्रः त्रिरात्रं त्रिरात्रि त्रिरात्रम्। पूरीकृत्य इत्यत्र एषः समासः। गतिसमासः कर्मधारयः प्रादिसमासः नयसमासः। गतिसमासः प्राग्ग्रीषुरान्निपाताः अनेन गतिसंज्ञा कुगतिप्रादयः इत्यनेन समासः। शीङ् धातोः निजन्तरूपं किम्? शापयति शातयति शासयति शाययति शाययति। दिदृक्षति इत्यत्र कः प्रत्ययः? णिच् यक् सन् श्यङ् सन् प्रत्ययः। ह्रीं धातोः सनन्तं रूपं किम्? जिहीर्षति हरिष्यति हरति हारयति जिहीर्षति। जिघ्रति इत्यस्य णिजन्तरूपं किम्? घ्राययति जिगृक्षति घ्रापयति जिघ्रयति घ्रापयति। चूषति इत्यस्य सनन्तरूपं किम्? चुचूषिषति चुयूषिषति चुचूषिषति चुचूषिषति चुचूषिषति। रामः त्वां पश्यति इत्येतस्य कर्मवाच्यमिदम्। रामेण त्वं दृश्यते त्वया रामः दृश्यते त्वया रामः दृश्यसे रामेण त्वं दृश्यसे। रामेण त्वं दृश्यसे। सर्वैः अनुज्ञायताम् इत्यस्य कर्तरि रूपमस्ति। सर्वे अनुजानन्तु। सत्यं जयति इत्यस्य भाववाच्यं किम्? सत्येन जीयते। बालाः अधिकं शेरते इति वाक्यं कस्मिन् प्रयोगे अस्ति? बालाः अधिकं शेरते कर्तरि प्रयोगे अस्ति।
सीता अमून् लिखति इत्यस्य वाच्यपरिवर्तनमिदम्। सीतया अमी लिख्यन्ते कंसः रिक्तस्थानं क्रुध्यति। कंसः कृष्णाय क्रुध्यति। क्रुध द्रुहेर्ष्यासूयानां यं प्रतिकोपः इति सूत्रं वर्तते। उभयतः सीताम् पठने ममिच्छास्तीति वाक्ये पठने इत्यस्य कारकं किम्? अधिकरणकारकम्। स्निह धातोः योगे का विभक्तिः? सप्तमी विभक्तिः। विना रिक्तस्थानं वीणा मीनाः न जीवन्ति। जलेन विना जलं विना। अत्र जलेन इति विकल्पः अस्ति, अतः जलेन विना मीनाः न जीवन्ति। साधियान् अयं प्रयोगः। आसनात् प्रेक्षते। रिक्तस्थानं पराजयते। शास्त्रात् पराजयते। अधोलिखितेषु शुद्धं रूपं चिनुत। द्वितीयः विकल्पः साधुः। उट्टङ्कणम्। ष्टुनाष्टुः इत्यनेन ष्टुत्वसन्धिः। अधोदत्तेषु शुद्धं रूपमेतत्। द्वितीयः विकल्पः साधुः आवश्यकम्। शुद्धं रूपं चिनुत। तृतीयः विकल्पः श्वश्रूः। दीर्घ ऊकारान्तः स्त्रीलिङ्ग शब्दः श्वश्रूः। इदं शुद्धं रूपमस्ति। वाग्मी। गकारद्वयं यत्र वर्तते द्वितीये विकल्पे वाचो ग्मिनि इति सूत्रं वर्तते। डुदाय धातोः लोट लकारे मध्यमपुरुषैकवचनरूपम् एतत्। देहि। वृद्धिसन्धेः उदाहरणमेतत्। रामेति राम इति गुणसन्धि। नारी अपि यणसन्धिः। गण ईशः गुणसन्धि। एकैकः एक एकः वृद्धिसन्धिः। एकैकः। प्रमदेव इत्यत्र अयं सन्धिः। प्रमदा इव आकारिकारयोः स्थाने एकारादेशः। गुणसन्धिः। स्वस्त्री शब्दस्य संबोधन प्रथमा विभक्तेः एकवचनरूपं किम्? हे स्वसः। लिह् शब्दस्य प्रथमैकवचने किं रूपम्? लिट्। जहति इत्यत्र किं वचनम्? जुहोत्यादिगणस्य अयम् ओहाक् त्यागे धातु। जहाति इति एकवचनमस्ति, जहति इति बहुवचनमस्ति। जहति इत्यत्र किं वचनं? बहुवचनं। लभ धातोः लोट् लकारे मध्यमपुरुषैकवचनरूपम्। लभ धातुः आत्मनेपदी धातुः वर्तते। लोट लकारे रूपाणि मध्यमपुरुषैकवचनं लभस्व। योगी इत्यत्र कः कृत् प्रत्ययः? ई इनि घिनुण की। घिनुण प्रत्ययः। अत्र सूत्रं किम्? बृहत् सूत्रमस्ति
सम्पृचानुरुधाङ् यमाङ् यस् परिश्री संसृज इति सूत्रम्। घिनुण् प्रत्ययः। युञ्जानः इत्यत्र कः प्रत्ययः? युञ्जानः। शानच् प्रत्ययः। चूडामतुप्। चूडावान्। भानोरपत्यम्। भानुः भानवः भानुयिः भानोः। भानवः शुद्धमुत्तरम्। द्वितीयः खण्डः सामान्यज्ञानं मानसिकयोग्यता च। षड् त्रयोदश द्वादश। अत्र षड् इत्यनेन द्वि इत्यस्य गुणनं कृतमस्ति, अतः द्वादश आगतम्। तत्र एकसङ्ख्यायाः योगः त्रयोदश जातम्। षड् द्वादश त्रयोदश। तथैव पञ्चपञ्चाशत् मध्ये रिक्तस्थानमस्ति, अग्रे एकमेकं शून्यम्। अतः पञ्चपञ्चाशत् इत्यस्य द्विगुणितं भवति एकमेकं शून्यम्। एकम् इतोपि योगं कुर्मः चेत् तर्हि एकम् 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 एकादशोत्तर एकशतम् इति शुद्धमुत्तरम्। एकम् एकम् एकम्। मार्गः यानम्। मार्गे यानं चलति। समुद्रे किम्? समुद्रे नौका चलति। युग्मेषु विजातीयं युग्मं चिनुत। अत्र रामरावणौ विरोधिनौ, भीमदुर्योधनौ विरोधिनौ, कृष्णकंसौ विरोधिनौ, नरनारायणौ विरोधिनौ न स्तः, अतः नरनारायणौ इति शुद्धमुत्तरम्। कस्यचित् विक्रेतुः समीपे 400 फलानि सन्ति, 400 फलानि सन्ति। तेषु सः 6,200 फलानि विक्रीतवान् चेत् तर्हि अवशिष्टफलानां प्रतिशतता का? पश्यामः विकल्पान्। 6,200 विक्रीतवान्। 200 इत्यत्र 50% भवति, अतः 50%तः किञ्चित् अधिकं विक्रीतवान्, अतः अत्र विकल्पः अस्ति 48.5 इति शुद्धमुत्तरम्। मोहिनी अट्टं कस्य राज्यस्य प्रसिद्धं नृत्यमस्ति? शास्त्रीयं नृत्यमेतत् केरलस्य अस्ति। अजन्ता एलोरा चित्रकला विद्यते। महाराष्ट्रे औरंगाबाद जनपदे अजन्ता एलोरा गुहा अस्ति। तत्र गुहाभित्तिषु चित्रकला वर्तते महाराष्ट्रे। मानवाधिकारदिवसः कदा परिपाल्यते? डिसेम्बर् मासस्य 10मे दिनाङ्के मानवाधिकारदिवसः भवति। भगवद्गीतायां विद्यमानानां श्लोकानां संख्या 700। इदं ज्ञानेन्द्रियम्। पादः कर्मेन्द्रियम्, पाणिः कर्मेन्द्रियम्, पायुः कर्मेन्द्रियम्, चक्षुः ज्ञानेन्द्रियम्। चक्षुः। भागीरथी अलकनन्दा इत्यनयोः नद्योः संगमस्थाने विद्यमानः केन्द्रीयसंस्कृतविश्वविद्यालयस्य परिसरः एषः। भागीरथी अलकनन्दा नदी उत्तराखण्डे वर्तेते। उत्तराखण्डे च केन्द्रीयसंस्कृतविश्वविद्यालयस्य परिसरस्य नाम वर्तते रघुनाथकीर्तिपरिसरः। साम्प्रतिकः राज्यसभाध्यक्षः असौ। राज्यसभाध्यक्षः पदेन उपराष्ट्रपतिः भवति। यः उपराष्ट्रपतिः सः राज्यसभाध्यक्षः,
अतः अधुना राज्यसभाध्यक्षः वर्तते वेङ्कय्या नायडू, उपराष्ट्रपतिरपि अयम्। गुरुग्रन्थ साहिब अनेन धर्मेण सम्बद्धः। जैन, हिन्दू, इस्लाम, सिख धर्मस्य वर्तते। जीएसटी इत्यस्य विस्तृतरूपम् अस्ति गुड्स् एंड सर्विसेस् टैक्स। तृतीयः विकल्पः साधु। झारखंड राज्यस्य राजधानी का वर्तते रांची, झारखंड राज्यस्य राजधानी। विकल्पेषु भिन्नः विकल्पः GI AB XY PQ। अत्र पश्यामः ए अनन्तरं बी आगच्छति एव, मध्ये एकमपि अक्षरं लुप्तं नास्ति, PQ अपि तथैव अस्ति, XY अपि अस्ति, परन्तु GI मध्ये एकम् अक्षरं लुप्तम् अस्ति, GHI भवति। GI इति भिन्नः विकल्पः, GI इति शुद्धम् उत्तरम्। ACFJ अग्रिमः क्रमः कः? अग्रिमम् अक्षरं किम्? अत्र पश्यामः यदि ए अनन्तरम् एकम् अक्षरं स्थगितं भवति बी, सी अनन्तरम् अक्षरद्वयं DE, F अनन्तरम् अक्षरत्रयं GHI, J अनन्तरम् अक्षरचतुष्टयं स्थगितं भवति चेत् अस्माकम् उत्तरं शुद्धम् आगमिष्यति। KLMN चत्वारि अक्षराणि स्थगितानि। अग्रिमम् अक्षरं वर्तते O, J अनन्तरं KLMN, एतानि अक्षराणि स्थगितानि सन्ति। अग्रिममस्ति O इति, साधु उत्तरम्। दिनं रात्रिः, पौर्णमासी। अत्र सम्बन्धः वर्तते विलोमसम्बन्धः। दिनस्य विलोमपदं भवति रात्रिः। पौर्णमासी इत्यस्य विलोमपदं किं? पश्यामः विकल्पेषु। अमावास्या। सर्पः, मण्डूकः, नकुलः। सर्पस्य मण्डूकस्य च कः सम्बन्धः? बलदृष्ट्या पश्यामः। सर्पः मण्डूकात् अधिकः बलशाली वर्तते। सर्पमण्डूकयोर्युद्धे सर्पः अधिकः बलशाली, मण्डूकः न्यून बलशाली वर्तते। नकुलात् न्यून बलशाली कः? सर्पः, साधु उत्तरम्। समस्याचित्रेषु कश्चन विशिष्टः क्रमः अस्ति। अत्र पश्यामः, अत्र आयते अस्मिन् गोलः वामपार्श्वे अस्ति। अग्रिमचित्रे गोलः दक्षिणपार्श्वे भवति। अग्रिमचित्रं रिक्तस्थानमस्ति, ततः अग्रे गोलः अधोभागे वामपार्श्वे भवति। अतः वयम् अनुमातुं शक्नुमः यत् आयते गोलः इतः अत्र समक्षं दक्षिणतः गच्छति, तदा अधः गच्छति, तदा अत्र आगच्छति। अतः एतदनन्तरं का अवस्था भविष्यति? अत्र इति, साधु पश्यन्तु। अत्र आसीत्, अत्र आगतम्। प्रतिमानाटकमसौ लिलेख। प्रतिमानाटकस्य रचयिता कः? भासः। कोङ्कणी भाषा कस्मिन् राज्ये प्रसिद्धा? कोङ्कणी, कोङ्कणप्रदेशः गोवा भवति, अतः कोङ्कणी भाषा गोवा राज्ये प्रसिद्धा अस्ति। 1920 वर्षस्य जनगणनानुगुणं भारते स्त्रीणां साक्षरतायाः प्रतिशतता वर्तते 65.46%। भारतीय संविधाने प्रादेशिक भाषाणाम् उल्लेखः कस्याम् अनुसूच्याम् अस्ति? 22 भाषाः सन्ति संविधाने, भारतीयाः संविधानभाषाः वर्तन्ते। एतत् वर्णनम् 8म्यां सूच्यां वर्तते।
यदि 18 जनवरी मङ्गलवासरः तर्हि 18 फर्वरी कः वासरः? अत्र तु गणनामपि कर्तुं शक्नुमः। सामान्यः प्रश्नः। सामान्यतया गणनां कुर्मः चेत् शुक्रवासरः उत्तरम् अयस्यति। पश्यन्तु, अत्र यः सम्बन्धः सः एव सम्बन्धः अत्र भवति। अत्र पश्यामः, एतयोः संख्ययोः योगः अधः अस्ति। 16 योगः 26, परिणामः 42। अधुना अत्र पश्यामः, 37 योगः 32, परिणामः कः आगमिष्यति? 68 इति उत्तरं साधु भवति। 68। प्रदत्तेषु युग्मेषु असम्बद्धं युग्मं चिनुत। व्यक्तिः समाजः। व्यक्तिः समाजे भवति, वर्णः पदे भवति, पदं वाक्ये भवति, परन्तु आतपः जले न भवति। अतः असम्बद्धं युग्मम् अस्ति आतपः जलम्। पश्यामः संख्याः। अत्र यः सम्बन्धः तत्रैव द्वितीयचक्रेऽपि सम्बन्धः भवेत्, स्थापनीयः अस्माभिः, तदैव साधु उत्तरम्। विकल्पान् पश्यामः। अत्र पश्यामः, 4 इत्यस्य गुणनं कृतं 5 इत्यनया संख्यया सह। 5 चौका 20। पुनः अत्रापि एवं क्रमेण त्रिसंख्यया सह गुणनं कृतं 2 तिया 6। 20 धन 6 26 भवति। अत्रापि पश्यामः पुनः, 6 चौका 24, 6 पंजा 30। 30 धन 24 कियत् भवति? 54 भवति। उत्तरं, शुद्धम् उत्तरं 54। यदि साङ्केतिकभाषायां, कूटभाषायां डॉक्टर इत्यस्य शब्दः EPDUPS इति लिख्यते चेत् तर्हि गोट् इत्यस्य सङ्केतः कः? अत्र वयं पश्यामः, D इत्यस्य स्थाने E कृतमस्ति, O इत्यस्य स्थाने P कृतमस्ति, C इत्यस्य स्थाने D, T इत्यस्य स्थाने U। एवं क्रमं यदि पश्यामः चेत् अग्रिमम् अक्षरं प्रयुक्तमस्ति, अग्रिमम् अक्षरं प्रतिसंस्थापितमस्ति। D स्थाने E, एकमेकम् अग्रम्। अतः G स्थाने वयमपि H स्थापयामः, O इत्यस्य स्थाने P स्थापयामः, A इत्यस्य स्थाने B स्थापयामः, T इत्यस्य स्थाने U स्थापयामः। तर्हि पश्यामः, HPBU इति शुद्धम् उत्तरं भवेत्। खजुराहो इति शिल्पकलामन्दिराणि कुत्र विद्यन्ते? खजुराहो मन्दिराणि मध्यप्रदेशे वर्तन्ते, छतरपुर जनपदे सन्ति। महर्षि वाल्मीकि संस्कृत विश्वविद्यालय कस्मिन् राज्ये राजते? महर्षि वाल्मीकि संस्कृत विश्वविद्यालयः राज्य सर्वकार द्वारा संस्थापितः विश्वविद्यालयः हरियाणा राज्ये वर्तते, कैथल जनपदे अस्ति। राष्ट्रीय शिक्षा दिवसः प्रतिवर्षं कदा आचर्यते? नवंबर मासस्य 11तमे दिनाङ्के। गुरुर्गुरुतमो धाम इति इदम् अस्याः एव संस्थायाः ध्येयवाक्यमस्ति। एतत् ध्येयवाक्यं तु नेशनल काउन्सिल फॉर टीचर एजुकेशन NCTE इत्यस्याः संस्थायाः विद्यते। एषु गायकः कः? पंडित रविशंकरः, बिस्मिल्लाह खान, भीमसेन जोशी, बिरजू महाराज। बिरजू महाराजः कथकनृत्येन सम्बद्धः अस्ति। कथकगुरुः वर्तते। बिस्मिल्लाह खानः शहनाईवादकः वर्तते। पंडित रविशंकरः सितारवादकः वर्तते। तर्हि गायकः कः अवशिष्टः? भीमसेन जोशी वर्यः। भारत रत्न सम्मानितः भीमसेन जोशी।
संस्कृतदिवसः कदा परिपाल्यते? संस्कृतदिवसः श्रावणमासस्य पूर्णिमायां तिथौ परिपाल्यते। रक्षाबन्धनदिवसे संस्कृतदिवसः भवति। श्रावणपूर्णिमायां रक्षाबन्धनमपि भवति। सन्तोष ट्राफी कया क्रीडया सम्बद्धः अस्ति? प्रसिद्धम् अस्ति फुट्बाल् क्रीडया सम्बद्धः सन्तोष ट्राफी वर्तते। सम्भाषणसन्देशः संस्कृतभारत्याः पत्रिका वर्तते। मासिकी एषा पत्रिका वर्तते संस्कृतस्य। अस्याः सम्पादकः कः? विश्वासः दिनेशकामतः जनार्दन हेगडे कृष्णशास्त्री। सम्भाषणसन्देशस्य सम्पादकः वर्तते विद्वान् जनार्दन हेगडे। एतेषु भिन्नः कः? मयूरः हंसः कपोतः कुक्कुरः। मयूरः हंसः कपोतः एते पक्षिणः सन्ति। कुक्कुरः भिन्नः अस्ति। शुद्धमुत्तरं कुक्कुरः। यदि दर्पणे सपादसप्तवादनं समयः अस्ति तर्हि वास्तविकः समयः कः? दर्पणे सर्वदा दक्षिणभागे यदङ्गं भवति तत् वामभागे परिवर्तितं भवति। अतः समयः भवति पादोनपञ्चवादनम्। रूपकम् आरोपः उपमा सादृश्यसम्बन्धः भवति। सादृश्यम्। शिक्षणाभिरुचिः कक्षायां कोलाहलस्य कारणं भवति। किं कारणं कोलाहलस्य? अत्यधिकछात्रसङ्ख्या? आम्, भवितुं शक्यते। शिक्षकस्य औदासीन्यम्? अवश्यं। विषयस्य नीरसप्रस्तुतिः? अवश्यं कारणम्। उपर्युक्तं सर्वम्? आमां सत्यम्। उपर्युक्तं सर्वं कोलाहलस्य कारणम्। शिक्षकः कीदृशीं शिक्षणसामग्रीं कक्षायां प्रस्तुतीकुर्यात्? अत्र शुद्धम् उत्तरं वर्तते तथ्यपूर्णसामग्रीम्। कक्षायां समस्यानां दूरीकरणार्थं मनोवैज्ञानिकसिद्धान्तानां प्रयोगं करोति अध्यापकः। कक्षाशिक्षणे किञ्चित् मनोरञ्जनं भवति चेत् तर्हि अध्ययनं रुचिकरं भवति। कक्षायां छात्राणाम् उपवेशनव्यवस्थायां प्रथमपङ्क्तौ केवलं मेधाविनः छात्राः स्युः, केवलं मन्दमतिछात्राः भवेयुः, केवलं सुन्दराः छात्राः स्युः। यथा समयं परिवर्तनं स्यात्। तर्हि शुद्धम् उत्तरमस्ति यथा समयं परिवर्तनं स्यात्। अध्यापकः कक्षायाः प्रवेशात् प्राक् किं करोति? वस्तुतः ये विकल्पाः दीयन्ते ते सर्वेपि विकल्पाः सम्बद्धाः भवन्ति, परन्तु तेषु अपि विकल्पेषु कः विकल्पः साधुतरः महत्तरः वर्तते तस्यैव चयनं करणीयं भवति अत्र शिक्षणाभिरुचिखण्डे। अतः प्रवेशात् प्राक् महत्त्वपूर्णमस्ति पाठयोजनायाः निर्माणम्। शिक्षकः कक्षाकार्यं कारयति। कक्षाकार्यं किमर्थं कारयति? कृत्वाधिगमाय कक्षाकार्यं कारयति। यतोहि कृत्वा अधिगमनं सरलं भवति, शीघ्रं भवति। अतः अध्यापकेन प्राथमिकता देया। उच्च आदर्शविचारेभ्यः प्राथमिकता देया, न तु कठोरानुशासनाय धार्मिकविश्वासाय संस्थाप्रधानस्य आदेशः। शिक्षकस्य वास्तविकं कार्यमस्ति। किं कार्यं वास्तविकं? छात्राणां नियुक्तिः वा? न। छात्रेभ्यः परीक्षोत्तीर्णतायै योग्यतादानं न। शिक्षायाः उद्देश्यं परीक्षोत्तीर्णता नास्ति। अध्ययनाय प्रेरणाप्रदानम् अनुशासनशिक्षणम्। अनुशासनशिक्षणं तु शिक्षकात् भिन्नः अपि कश्चन दातुं शक्नोति। अतः अध्ययनाय प्रेरणाप्रदानमिति साधुतरः विकल्पः प्रतिभाति। शिक्षणं किमर्थम्? अधिकाङ्कान् प्राप्तुं न। शिक्षणम् अधिकाङ्कान् प्राप्तुं नास्ति। शिक्षणम् अधिगमाय भवति। अधिगमो नाम व्यवहारपरिवर्तनम्। अतः साक्षात् उत्तरं वदामः व्यवहारपरिवर्तनार्थं शिक्षणं भवति। शिक्षणोद्देश्यानाम् आरोही क्रमः कः? पूर्वं किं क्रियते अनन्तरं किं क्रियते? साक्षात् उत्तरं वदामः पूर्वम् अवबोधात्मकम् उद्देश्यं पूर्यते, अवबोधानन्तरं
अवबुद्धां सामग्रीं छात्रः स्मरति तदनन्तरं स्मृतायाः सामग्र्याः अनुप्रयोगं करोति, न विश्लेषणं करोति। विश्लेषणानन्तरम् अनुप्रयोगात्मकम् उद्देश्यम् अन्ते आगच्छति। अतः अवबोधात्मकं, स्मरणात्मकं, विश्लेषणात्मकम्, अनुप्रयोगात्मकम् इति। द्वितीयः विकल्पः साधुः। आचार्यः पूर्वरूपम् अन्तेवासी। एतद् वाक्यं शिक्षावल्याः वर्तते। आचार्यः पूर्वरूपम् अन्तेवासी उत्तररूपम् इति साधु। वैदिकशिक्षायाः अनिवार्यमङ्गं किमस्ति? तीर्थाटनं कर्तुं शक्यते, परन्तु अनिवार्यं नास्ति। देशाटनं कर्तुं शक्यते, अनिवार्यं। नामसङ्कीर्तनं क्रियते, नापि क्रियते, परन्तु ब्रह्मचर्यम् अनिवार्यम्। ब्रह्मचर्याश्रमे एव वैदिकशिक्षायाः व्यवस्था कल्पिता आसीत्। प्राचीनकाले गुरुकुलेषु अनध्यायतिथि आस्ताम्, ययोः अध्ययनं वर्जितमासीत्। अष्टमी तिथिः, प्रतिपदा तिथिः। गृहकार्यं छात्रः स्वयं कृतवान् न वेति कथं ज्ञातुं शक्यते? गृहकार्ये प्रदत्तविषयेण सह सम्बद्धप्रश्नकरणेन अध्यापकः ज्ञातुं शक्नोति यत् छात्रः स्वयं कृतवान् न वा। गृहकार्यं भवेत् कीदृशं? क्रियात्मकं, सृजनात्मकं, विश्लेषणात्मकं, त्रयमपि। क्रियापि आवश्यकी, सर्जनापि, विश्लेषणमपि आवश्यकम्। शिक्षकस्य वास्तविकं मूल्याङ्कनं कः करोति? शिक्षकस्य वास्तविकं मूल्याङ्कनं कः करोति? शुद्धमुत्तरमस्ति छात्रः। छात्रः एव शिक्षकस्य वास्तविकः मूल्याङ्कनकर्ता अस्ति। उत्तमसमाजस्य निर्माणं कदा भवति? यदा सर्वेभ्यः जनेभ्यः मुक्तरूपेण सर्वं लभ्यते? न। यदि एवं लभ्यते चेत् जनाः अकर्मण्याः भवन्ति। सर्वेभ्यः धनदानेन? न। धनं दत्तं धनं तु शीघ्रमेव समाप्तं भवति। अतः शिक्षां प्राप्तुं सदा यदा सर्वेभ्यः समानावसरः लभ्यते तदानीम् उत्तमसमाजस्य निर्माणं भवति। यतोहि शिक्षिताः जनाः स्वयमेव कार्यं कृत्वा धनार्जनं कर्तुं शक्नुवन्ति। धनं यदि लभ्यते चेत् मुक्तरूपेण सर्वाणि अपि वस्तूनि उपलब्धानि भवन्ति। अतः सर्वेभ्यः समानावसरः शिक्षायाः लभ्यते चेत् उत्तमसमाजस्य निर्माणं भवति। मुदालिर् आयोगस्य अन्यत् नाम किमस्ति? सरलमस्ति, माध्यमिकशिक्षायोगः। प्रस्ताविते नेशनल एजुकेशन पॉलिसी 2019 इत्यत्र परिकल्पिता शैक्षिकसंरचना का अस्ति? अत्र अस्ति 5 3 3 4 एवं वर्षाणि शैक्षिकसंरचना वर्तते। वर्तमानसमये प्राथमिकशिक्षायाः दुर्दशायाः मुख्यकारणं किमस्ति? प्राथमिकशिक्षायाः दुर्दशा जाता, कारणं किम्? वैयक्तिकपरिवारः? न। छात्राः दूरदर्शनादिकं समयं यापयन्ति, तदपि कारणं नास्ति। मार्गदर्शकपुस्तकानाम् उपरि विश्वासः? तत्रापि न। तानि पुस्तकानि तु सहयोगं कुर्वन्ति। शिक्षकछात्रयोः विषमानुपातः। यावन्तः छात्राः भवन्ति तेषु एकः वा द्वौ वा अध्यापकौ अपेक्षितौ इति यथा नियमं तु 30 छात्रेषु एकः अध्यापकः भवेत्, परन्तु भारते तथा नास्ति। अतः शिक्षायाः दुर्दशा, सर्वेषु छात्रेषु ध्यानं दातुं न शक्यते। अपराधिनां बालानां समस्या निवारणाय शिक्षकेण उपचारात्मकप्रविधिः आश्रयणीयः। समस्यायाः निवारणाय समस्या अस्ति चेत् उपचारः आवश्यकः। यदि बहिः निष्कासयामः चेत् ते उद्दण्डाः, असभ्याः नागरिकाः भविष्यन्ति। दण्डः कस्याश्चित् समस्यायाः समाधानं नास्ति,
प्राचार्यः सूचनीयः। एकः प्राचार्यः सर्वान् छात्रान् कथम् अनुशासितान् कर्तुं शक्नोति? तस्य प्राचार्यस्य अपि हस्ताः अध्यापकाः एव भवन्ति। प्राचार्यः अपि अध्यापकानां द्वारा एव छात्रेषु परिवर्तनं करोति। अतः उपचारात्मकप्रवृत्तिः आश्रयणीयः अध्यापके। अधोदत्तेषु कः विकल्पः? जीवनमूल्यं नास्ति। परोपकारः एकं जीवनमूल्यमस्ति। सहनशीलता अपि बन्धुत्वं। पराधीनता नास्ति। पराधीनता जीवनमूल्यस्य बाधा अस्ति। छात्राणां चरित्रनिर्माणे सर्वाधिका महत्त्वपूर्णभूमिका एतस्य। चरित्रनिर्माणे वस्तुतः चरित्रस्य शिक्षा उपदेशेन न दीयते। चरित्रस्य शिक्षा तु यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तत्र न वर्तते। अतः अध्यापकः यदि स्वयम् आदर्शपूर्णं चारित्रिकं जीवनं जीवति चेत् तदानीं छात्राः अपि चरित्रवन्तः भवन्ति। अतः अध्यापकस्य आदर्शपूर्णचारित्र्यस्य महत्त्वपूर्णा भूमिका वर्तते छात्राणां चरित्रनिर्माणे, न तु उपदेशस्य, न तु गाथापठनस्य, न तु धार्मिकशिक्षायाः। कस्याम् अवस्थायां छात्रेषु शारीरिकवैचारिकझञ्झावातः भवति? संवेगानां विकासः अस्मिन् वयसि तीव्रतरः भवति। अतः किशोरावस्थायां शारीरिकवैचारिकझञ्झावातः भवति। यतोहि शारीरिकविकासः अपि तस्मिन् समये तीव्रः भवति। शिक्षामनोविज्ञानं विशेषतः अध्ययनं करोति। मनोविज्ञानं नाम व्यवहारस्य विज्ञानम्। अतः शिक्षासम्बद्धस्य व्यवहारस्य अध्ययनं करोति शिक्षामनोविज्ञानम्। अतः अत्र उत्तरं व्यवहारस्य। छात्राणाम् आवेगस्य दमनेन, आवेगः यदि दम्यते चेत् तर्हि अनुशासनं भवति न भवति। विद्रोहभावना जागरिता भवति, आम् विद्रोहभावना। सृजनात्मकशक्तिः कुण्ठिता भवति, आम् छात्रः किमपि चिन्तयितुं न शक्नोति। अतः बि एण्ड् सी इति उभयमपि साधु अस्ति। शरणत्रयी केषामस्ति? शरणत्रयी बौद्धानामस्ति। बुद्धं शरणं गच्छामि, संघं शरणं गच्छामि, धम्मं शरणं गच्छामि इति शरणत्रयी बौद्धानामस्ति। ग्रोस् डोमेस्टिक् प्रोडक्ट् GDP इत्यस्य 6% व्ययः सर्वकारेण शिक्षायै करणीयः इति प्रथमतः केन कथितम्? राममूर्तिसमित्या एतत् प्रतिवेदनं दत्तमस्ति। वस्तुतः 86 ऊनविंशशततमवर्षे या शिक्षानीतिः, राष्ट्रीया शिक्षानीतिः समागता आसीत्, तत्र पुनरीक्षणं कर्तुं राममूर्तिसमितिः घटिता आसीत्। 90 ऊनविंशशततमे वर्षे तया समित्या प्रतिवेदनं दत्तं। तत्र उक्तं GDP इत्यस्य 6% भागः व्ययः शिक्षायै करणीयः। भारते शिक्षायै अत्यन्तम् अल्पः व्ययः क्रियते। ग्रामीणछात्रप्रतिभानां विकासार्थं विशेषतया संस्थापिताः सन्ति नवोदयविद्यालयाः। वस्तुतः राममूर्तिसमित्याः एव प्रतिवेदनानन्तरं नवोदयविद्यालयानां घटनं कृतं वर्तते। अत्र मुख्यम् उद्देश्यं वर्तते ग्रामीणछात्राणां, प्रतिभाशालिनां छात्राणां विकासाय नवोदयविद्यालयानां स्थापना कृता अस्ति। शिक्षायाः उद्देश्यम् इदं नास्ति। संवेदनशीलतायाः विकासः, संवेगानां विकासः शिक्षायाः उद्देश्यमस्ति एव। कर्मस्वातन्त्र्यं सम्यक्। वैचारिकदास्ता न। संज्ञानात्मकविकासः आम्। शिक्षायाः उद्देश्यं नास्ति वैचारिकदास्ता। वैचारिकदास्ता तु शिक्षया अपाकरणीया अस्ति। अतः शुद्धमुत्तरमस्ति वैचारिकदास्ता।
शिक्षाग्रहणस्य मुख्योद्देश्यं स्यात् वृत्तिः, स्वावलम्बनं, पाण्डित्यप्राप्तिः, अनुशासनसम्पादनम्। अनुशासने सर्वाणि अपि पदानि आगच्छन्ति। अनुशासितं जीवनं यः जीवति सः सम्यक् अध्ययनं करोति, पाण्डित्यप्राप्तिः भवति। पाण्डित्यप्राप्तिः भवति चेत् वृत्तिः प्राप्यते, वृत्तिः प्राप्यते चेत् स्वावलम्बी भवति, आत्मनिर्भरः भवति। अतः अनुशासनसम्पादनं शिक्षाग्रहणस्य मुख्योद्देश्यं स्यात्। उत्तमशिक्षकः कुर्यात् आलङ्कारिकभाषया प्रयोगं न, श्यामपट्टस्य अधिकोपयोगं तथापि नास्ति, उचितमेव कर्तव्यं। परीक्षादृष्ट्या प्रश्नोत्तरज्ञापनम् एतत्तु नास्त्येव। सान्दर्भिकोदाहरणे विषयस्य स्पष्टीकरणं सत्यं। सान्दर्भिकोदाहरणैः विषयस्य स्पष्टीकरणं। श्रेष्ठाध्यापकः छात्रान् प्रीणाति, प्रेम करोति, सदाचारी भवति, परिश्रमी भवति, विषयस्य दक्षतां सम्पादयति। वस्तुतः सर्वेपि विकल्पाः सन्ति, परन्तु एतेषु विकल्पेषु सर्वोत्तमः विकल्पः कः इति अस्माभिः दृश्यते चेत् तर्हि विषयस्य दक्षतां यः सम्पादयति सः श्रेष्ठाध्यापकः। शिक्षकस्य प्राथमिकता अस्मिन् स्यात् परम्परापालने, पाठ्यक्रमपूर्तौ, वैज्ञानिकदृष्टौ, धनार्जने। वस्तुतः छात्रे वैज्ञानिकदृष्टेः आधानं यदि क्रियते चेत् सः शिक्षकः सफलः भवति। अतः वैज्ञानिकदृष्टौ प्राथमिकता भवेत् शिक्षकस्य। छात्रकेन्द्रितशिक्षणस्य कः अभिप्रायः? छात्रकेन्द्रितशिक्षणं नाम शिक्षणे छात्राणाम् अनुभवानाम् आवश्यकतानां च प्राधान्यं भवेत्। बालमस्तिष्के बलात् ज्ञानविज्ञानयोः पूर्णापेक्षया बालाभिरुचेः जागरणाय यत्नो विधेयः इति केन उक्तम्? रूसो वर्येण उक्तम्। छात्रः ज्ञानस्य निर्माता अस्ति, न तु प्राप्तिकर्ता इति विचारः। रचनावादस्य एषः विचारः वर्तते। कक्षायाम् अनुशासनहीनतायाः प्रमुखं कारणं किमस्ति? कक्षायां छात्रसङ्ख्यायाः न्यूनता न, एतत्तु अनुशासनाय उत्तमा भवति। अध्यापकस्य सौहार्दम् एतदपि अनुशासनं स्थापयति, न तु अनुशासनहीनतां करोति। शिक्षणविधयः छात्रस्तरानुकूलाः न सन्ति, सत्यं। यदि शिक्षणविधयः छात्रस्तरानुकूलाः न सन्ति चेत् अधिगमः सम्यक्तया न भवति। अधिगमः न भवति चेत् छात्राः अनुशासनहीनतां कुर्वन्ति, तेषां बुद्धिः इतरकार्येषु गच्छति। उच्छृङ्खलितछात्रेभ्यः दातव्यः शारीरिकदण्डः। दण्डः कस्याः अपि समस्यायाः समाधानं नास्ति, अतः यत्र दण्डः अस्ति तत्र न कुर्मः। प्रोत्साहनराशिः उच्छृङ्खलितछात्रेभ्यः कथं प्रोत्साहनराशिः? अतः नैदानिकोपचारः, निदानं भवति कारणस्य ज्ञानम्। अतः निदानं कृत्वा उच्छृङ्खलतायाः कारणं ज्ञात्वा उपचारः दीयते चेत् तर्हि उच्छृङ्खलितछात्राः अपि उत्तमाः भवितुं शक्नुवन्ति। अतः शुद्धमुत्तरमस्ति नैदानिकोपचारः। अन्तिमं खण्डं कुर्मः संस्कृतवाङ्मयं। मैत्रेयी याज्ञवल्क्योपाख्यानमत्र समुपलभ्यते। कुत्र अस्ति? बृहदारण्यकोपनिषदि वर्तते। सर्वं खल्विदं ब्रह्म इति महावाक्यं कुत्र राजते? छान्दोग्योपनिषदि। सांख्यकारिकाग्रन्थस्य प्रणेता कः? ईश्वरकृष्णः। न्यायदर्शनस्य प्रवर्तकः कः? अक्षपादगौतमः। साधनचतुष्टये कस्य गणना न भवति? नित्यवस्तुविवेकः भवति, मोक्षत्वं भवति, समाधिषट्सम्पत्तिः भवति। काम्यादि इति साधनचतुष्टये गणना न भवति। पुराणानुसारेण सर्गशब्दस्य कः अर्थः? सृज धातोः अर्थः अस्ति रचना, उत्पत्तिः। अतः सर्गशब्दस्य पुराणानुसारेण उत्पत्तिः इति अर्थः। नास्ति कीर्ति समं धनम् इति सूक्तिः कुत्र उपलभ्यते? वस्तुतः अयं श्लोकः, श्लोकस्य एकं चरणमस्ति।
एतत् कुत्र राजते? बृहन्नारदीयपुराणे एतद् वचनमस्ति। नास्ति कीर्तिसमं धनम्। प्रह्लादस्य पिता अयमासीत्। द्वितीयः विकल्पः साधुः हिरण्यकश्यपः प्रह्लादस्य पिता आसीत्। अयं राक्षसः आसीत्। एतस्य उद्धारार्थं भगवता हरिणा नरसिंहावतारः स्वीकृतः। शाकुन्तलोपाख्यानं कस्मिन् पर्वणि विद्यते? महाभारते शाकुन्तलोपाख्यानम् आदिपर्वणि विद्यते, यत्र दुष्यन्तशकुन्तलयोः किञ्चिदेव वर्णनं लभ्यते। दशरथस्य मन्त्री कः आसीत्? दशरथस्य मन्त्री सारथी च एकः एव जनः आसीत्, सः आसीत् सुमन्त्रः। ऋषेः पराशरस्य पुत्रः अस्ति। पराशरपुत्रः तु प्रसिद्धः व्यासः। अत्र व्यासः इति नाम नास्ति, कृष्णद्वैपायनः इति शुद्धमुत्तरम्। श्रीमद्भगवद्गीता महाभारतस्य कस्मिन् पर्वणि वर्तते? श्रीमद्भगवद्गीता युद्धारम्भे भवति, प्रथमदिने भवति। युद्धस्य प्रथमदिने च सेनायाः सेनापतिः आसीत् भीष्मः, पितामहः भीष्मः। अतः तस्य नाम्नि एव महाभारतस्य एकस्य पर्वणः नाम वर्तते भीष्मपर्व। अतः श्रीमद्भगवद्गीता भीष्मपर्वणि वर्तते। भीष्मस्य आद्यं नाम किम् आसीत्? भीष्मः गङ्गा शान्तन्वोः पुत्रः आसीत्। अतः गङ्गापुत्रः भीष्मः, तस्य आद्यं नाम देवव्रतः आसीत्। सौन्दरानन्दमहाकाव्यं कस्य कृतिः वर्तते? सौन्दरानन्दम् अश्वघोषस्य कृतिः वर्तते। दिलीपस्य गोसेवावर्णनं रघुवंशस्य कस्मिन् सर्गे अस्ति? द्वितीयसर्गे गोसेवावर्णनं वर्तते, यत्र नन्दिनी गोः सेवां करोति दिलीपः, सपरिवारः दिलीपः। शिशुपालोपाख्यानं कस्मिन् पर्वणि विद्यते? महाभारते एतत् उपाख्यानं लभ्यते। तत्र शिशुपालस्य वधः भवति। सभापर्वणि एतत् उपाख्यानं लभ्यते। बुद्धचरितमहाकाव्यस्य रचनाकारः कः? बुद्धचरितमहाकाव्यम् अश्वघोषेण रचितमस्ति। अश्वघोष इति शुद्धमुत्तरम्। महाभारतस्य अन्तिमः पर्वविशेषः कः अस्ति? अन्तिमः अष्टादशतमः पर्व कः? स्वर्गारोहणपर्व महाभारतस्य अन्तिमः पर्वविशेषः। वस्तुतः एतद् अनन्तरमपि महाभारतस्य भागः वर्तते, तस्य नाम वर्तते खिल अंश। तस्य गणनां केचन कुर्वन्ति, विद्वांसः केचन न कुर्वन्ति, परन्तु पर्वसु तु स्वर्गारोहणपर्व एव अन्तिममस्ति। वानरराजस्य सुग्रीवस्य मधुवनस्य पालकः आसीत् एषः वानरः। मधुवनम् इति एकम् उद्यानमासीत् सुग्रीवस्य राज्ये। तत्र कः तस्य वनस्य माली आसीत्, पालकः आसीत्? वस्तुतः सुग्रीवस्य एकः मातुलः आसीत्, सः वीरः आसीत् बहु। तस्य नाम आसीत् दधिमुखः। एको रसः करुण एव इति कुत्र उपलभ्यते? करुणरसस्य प्रसिद्धः श्लोकः उत्तररामचरिते वर्तते, भवभूतिना विरचिते। एको रसः करुण एव निमित्तभेदात्। वेणीसंहारनाटकस्य कर्ता कः? वेणीसंहारनाटकस्य कर्ता वर्तते भट्टनारायणः। यशसतिलकचम्पूः कस्य कृतिः? यशसतिलकचम्पूः सोमदेवस्य कृतिः विद्यते। सञ्चारिणी दीपशिखेव रात्रौ इति कस्मिन् काव्ये पठितम्? उपमायाः सर्वोत्तमम् उदाहरणम् एतत् वर्तते। कालिदासस्य उपमा अस्मात् श्लोकात् प्रसिद्धा वर्तते। रघुवंशे
एतद्वर्णनं प्राप्यते अज इन्दुमती स्वयंवर समये अयं श्लोकः अतः रघुवंशे सञ्चारिणी दीपशिखे वरात्रौ इति पठितमस्ति। षष्ठे सर्गे वर्तते रघुवंशे। एकमेव स्त्रीपात्रं कस्मिन् नाटके वर्तते। मालती माधवे बहूनि स्त्रीपात्राणि सन्ति, विक्रमोर्वशीये बहूनि सन्ति, बालचरितेऽपि बहूनि, मुद्रा राक्षसे स्वतः मुद्रा राक्षसविषये बहवः वदन्ति स्त्रीपात्ररहितं नाटकमस्ति, रूपकमस्ति मुद्रा राक्षसं, परन्तु चन्दनदासस्य पत्न्याः नामोल्लेखः अत्र अस्मिन् नाटके भवति। अतः मुद्रा राक्षसे एकमेव स्त्रीपात्रं चन्दनदासस्य पत्नी वर्तते। मुद्रा राक्षसे विश्वगुणादर्श चम्पू काव्यस्य कर्ता विश्वगुणादर्श चम्पू इति एकं काव्यं, तस्य कर्ता कः? वेङ्कटाध्वरिः। दैवायत्तं कुले जन्म मुदायत्तं तु पौरुषम् इति वचनं कस्मिन् नाटके विद्यते? एतद् वचनं कर्णस्य वर्तते। घटोत्कचस्य एव मुख्यं वर्णनं प्रतिमानाटके तु सीतायाः रामस्य वर्णनं वर्तते। मध्यमव्यायोगे भीम घटोत्कच योर्मध्ये युद्धः, हिडिम्बायाः वर्णनं। वेणीसंहारे तत्र दुर्योधनः नायकः मन्यते, तत्रैव कर्णस्यापि वचनं भवति। कर्णः वदति दैवायत्तं कुलजन्म मुदायत्तं पौरुषम्, अतः वेणीसंहारे तत् विद्यते। ललितलवङ्गं शिशुकाव्यस्य लेखकः कः? आधुनिकी एषा रचना वर्तते। ललितलवङ्गं शिशुकाव्यं बालकाव्यमस्ति। अस्य रचयिता अस्ति दिगम्बरमहापात्रः। ललितलवङ्गम् तण्डुलप्रस्थीयम् इति रूपकस्य प्रणेतायां विद्यते। तण्डुलप्रस्थीयम् आचार्य राधावल्लभ त्रिपाठी अस्य रूपकस्य प्रणेता वर्तते। शिवराजविजयं कीदृशं काव्यमस्ति? चम्पूकाव्यं, नाटकं, गद्यकाव्यं, पद्यकाव्यं। शिवराजविजयं संस्कृतस्य उपन्यासः वर्तते। गद्यकाव्यमस्ति, पद्यकाव्यं नास्ति, महाकाव्यमपि नास्ति, गद्यकाव्यमस्ति। समीक्षासौरभम् इत्याख्यग्रन्थस्य रचयिता अस्ति आधुनिककालिदासः, अभिनवकालिदासः, कविराजराजेन्द्रमिश्रः। समीक्षासौरभम् इति ग्रन्थं लिखितवान्। अस्मिन् ग्रन्थे प्रौढशास्त्रीयाः निबन्धाः सङ्कलिताः, लिखिताः सन्ति, रचिताः सन्ति। सम्प्रति ऋग्वेदस्य समुपलभ्य प्रचलन्ती च शाखा का अस्ति? ऋग्वेदस्य समुपलभ्य प्रचलन्ती च शाखा वर्तते शाकलशाखा। अध्वर्युः इति कस्य वेदस्य अपरं नाम वर्तते? अध्वर्युः ऋत्विगस्ति, कस्य? यजुर्वेदस्य। अतः यजुर्वेदस्य अपरं नाम वर्तते अध्वर्युः। अथर्ववेदस्य शाखा का अस्ति? अथर्ववेदस्य अन्तिमः वेदः अथर्ववेदस्य इति शाखा का अस्ति? कठ, शाङ्खायन, तैत्तिरीय, स्तौद शाखा अथर्ववेदस्य शाखा। सामवेदस्य ऋत्विग अस्ति। सामवेदस्य ऋत्विग अस्ति उद्गाता। वैषज्यवेदः इति कस्य वेदस्य नामान्तरमस्ति? वस्तुतः वैषज्यसम्बन्धितं वर्णनं मिलति अथर्ववेदे। चिकित्साशास्त्रं, रसायनशास्त्रम् अथर्ववेदे वर्णनम् अस्ति। अथर्ववेदस्य अपरं नाम वैषज्यवेदः इति कृतः वर्तते। गद्यात्मकः वेदः कः? गद्यात्मकः वेदः यजुर्वेदः। गद्यपद्यमिश्रणकारणादेव यजुर्वेदस्य एकः भागः कृष्णयजुर्वेद नाम्ना ख्यातः। ऋग्वेदे कति मण्डलानि सन्ति? ऋग्वेदे 10 मण्डलानि सन्ति। ऋग्वेदस्य ब्राह्मणम् अस्ति। शतपथब्राह्मणं यजुर्वेदस्य अस्ति।
गोपथ ब्राह्मणम् अथर्ववेदस्य अस्ति, ऐतरेय ब्राह्मणम् ऋग्वेदस्य अस्ति। कौशीतकी ब्राह्मणस्य नामान्तरमस्ति, कौशीतकी ब्राह्मणस्य नामान्तरम् अस्ति शाङ्खायन ब्राह्मणम्। ऋग्वेदस्य एतत् ब्राह्मणमस्ति। सत्यमेव जयते नानृतम् इति वाक्यं कस्याम् उपनिषदि विद्यते? सत्यमेव जयते नानृतम् इति प्रसिद्धं वाक्यं मुण्डकोपनिषदि वर्तते। द्वितीयः भागः लेखनात्मकः अस्ति। अत्र विकल्पाः न भवन्ति, लेखनं करणीयं भवति। आदौ तौ दृष्ट्वा गुरुरवदत्, बहुवचने परिवर्तनं, बहुवचने परिवर्तनम्। अतः कर्तरि क्रियायां च परिवर्तनं करणीयम्। तौ दृष्ट्वा, तौ इति कर्मपदमस्ति, अतः अत्र परिवर्तनं न भविष्यति। तौ दृष्ट्वा गुरवः अवदन् इति शुद्धम् उत्तरमस्ति। भगवती वाग्देवता मयि प्रसन्ना भवतु। अस्मिन् वाक्ये कर्ता कः? कर्तृपदं किमस्ति? भगवती वाग्देवता इति कर्तृपदमस्ति। न त्वन्या जायते मया, वाच्यपरिवर्तनं कुर्वन्तु। एतद् वाक्यम् अधुना कर्मवाच्ये अस्ति, अतः कर्तरि वाच्ये एव परिवर्तनं सम्भवमस्ति। अत्र कर्ता कः? अहं, मया। मया इत्यस्य अहं, जायते इत्यस्य जानामि, न त्वन्यां जानाम्यहम्। गुरवे निवेदयत् आर्यपूरितोऽयं प्रकोष्ठः। अस्मिन् वाक्ये क्रियापदं किमस्ति? न्यवेदयत् इति क्रियापदमस्ति, भूतकालिकं क्रियापदम्। हे प्रिये, त्वन्मुखमण्डलं कौमुदीव मे हृदयमाह्लादयत्, किमुपमानम् उपमेयं च। कौमुदी मुखमण्डलम्। अग्रे एकः गद्यांशः दत्तः आसीत् प्रश्नपत्रे। गद्यांशं पठित्वा पञ्चप्रश्नानाम् उत्तराणि देयानि आसन्। वस्तुतः गद्यांशः बृहद् भवति, अतः स्मरणे नास्ति। केचन प्रश्नाः स्मरणे सन्ति, तानेव कुर्मः। भारतीयाः कुत्र प्रावीण्यं भजन्ते? विविधासु कलासु प्रावीण्यं भजन्ते। अनुच्छेदे वस्त्राणि इत्यर्थे किं पदं प्रयुक्तं? मन्येऽहं वसनानि इति प्रयुक्तमासीत्। काः कथावशेषम् अगमन्? अस्य विषये गद्यांशः स्मरणे नास्ति। कस्मिन् विषये भारतवर्षमिदं खण्डान्तराण्य अतिशेते? क्षम्यतां, गद्यांशः स्मरणे नास्ति। के पञ्चदुर्लभाः? वस्तुतः गद्यांशस्य अन्ते एकः श्लोकः दत्तः आसीत्, अतः स्मरणे जातः। के पञ्चदुर्लभाः? अत्र अयं श्लोकः ख्यातः अस्ति। जननी जन्मभूमिश्च जाह्नवी च जनार्दनः, जनकः पञ्चमश्चैव जकाराः पञ्चदुर्लभाः इति। पञ्चदुर्लभाः: जननी, जन्मभूमिः, जाह्नवी गङ्गा इति, जनार्दनः कृष्णः ईश्वरः, जनकः जनकपुर्याः राजा जनकः इति। ततः परम् एकं पद्यं दत्तमासीत्। पद्यं पठित्वा पञ्चप्रश्नानाम् उत्तराणि देयानि आसन्। पद्यमित्थं वर्तते। सम्पदो महतामेव च आपदः, वर्धते क्षीयते चन्द्रो न तु तारागणः क्वचित्। प्रश्नान् पश्यामः। चन्द्रः कदा वर्धते, कदा च क्षीयते? वस्तुतः साक्षात् अस्य प्रश्नस्य उत्तरम् अत्र न वर्तते, तथापि अस्माभिः ज्ञायते एव। चन्द्रः कदा वर्धते? शुक्लपक्षे चन्द्रः वर्धते, कृष्णपक्षे चन्द्रः सततं निरन्तरं क्षीयते।
सम्पदः आपदः च केषाम् सम्पदः आपदः च केषाम् सम्पदः आपदः च महताम् महत् विभूतीनामेव सम्पदः अपि भवन्ति आपदः अपि भवन्ति कः न क्षीयते न वा वर्धते तारागणः न क्षीयते न वा वर्धते तथैव भवति सम्पदः आपदः इत्यनयोः अन्तनिर्देशं वचननिर्देशं च कुरुते अन्तनिर्देशम् अकारान्त जकारान्त इति सम्पत् इति तकारान्त आपत् इति तकारान्त शब्दौ स्तः तत्र बहुवचनान्तौ अधुना अत्र सन्ति सम्पदः बहव्यः सम्पदः आपदः बहव्यः आपदः इति श्लोकस्थम् अव्ययपदद्वयं चिनुत श्लोके अव्ययपदानि सन्ति एव च न तु क्वचित् कस्मिंश्चित् एकस्मिन् विषये 50 शब्देषु निबन्धो लेख्यः पित्रातुल्यः पुत्रः पितुः गुणाः पुत्रे अपि आगच्छन्ति अतः यथा पिता भवति तथा पुत्रः भवति पिता यदि धार्मिकः भवति चेत् पुत्रः अपि धार्मिकः भवति पितरि ये उत्तमाः गुणाः भवन्ति ते पुत्रे अपि आगच्छन्ति इत्यादिकं लेखितुं शक्नुमः अज्ञानं खलु कष्टम् अज्ञानेन मानवः पशुतुल्यः भवति सः आत्मनः कार्याणि सुष्ठुतया कर्तुं न शक्नोति अज्ञानकारणादेव एकः जनः सम्यक्तया जीवनमपि यापयितुं न शक्नोति ऐश्वर्यं प्राप्तुं न शक्नोति समाजे अज्ञानकारणात् तस्य आदरः न भवति इत्यादिकं वयं लेखितुं शक्नुमः प्रियं मे भारतम् अत्र तु बहु किमपि लेखितुं शक्नुमः मम भारतं सर्वदेशे मम प्रियं भारतं सर्वेभ्यः देशेभ्यः सुन्दरमस्ति अत्र 6 ऋतवः भवन्ति अत्र विविधानि पर्वाणि आचरितानि भवन्ति अत्रत्याः जनाः उत्सवप्रियाः वर्तन्ते अत्रत्याः महिलाः कर्मणि दक्षाः भवन्ति अत्रत्यानि लोकगीतानि अत्रत्या संस्कृतिः संस्कृताध्यापको भवेयम् अत्रापि अहं संस्कृताध्यापकः भवेयं यतोहि संस्कृतं देववाणी वर्तते गीर्वाणवाणी वर्तते सर्वासु भाषासु संस्कृतं मुख्या भाषा अस्ति वैज्ञानिकी भाषा अस्ति शुद्धा परिष्कृता भाषा अस्ति संस्कृताध्यापकः यदि भवेयं चेत् संस्कृतिरक्षकः अपि भवितुं शक्नुयाम् यतोहि अस्माकं संस्कृतिः संस्कृते एव वर्तते संस्कृति संस्कृताश्रिता इत्थं वयं लेखितुं शक्नुमः धन्यवादाः यदि त्रुटयः सन्ति चेत् क्षम्यताम्